अभिवादये अहमस्मि गवीषद् द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। बिहारराज्ये भाजपा विधायकदलीयम् उपवेशनम् अद्य नूतनस्य नेतुः भवेत् चयनम्। श्वः च राष्ट्रियजनतान्त्रिकसंयुतेः विधायकदलीये उपवेशने मुख्यमन्त्रिणः नाम्नः भविष्यति अनुमोदनम्। निर्वाचनायोगस्य दलम् अद्य पश्चिमबङ्गालराज्ये मतदातृसूच्याः विशेषगहनपुनरीक्षणक्रमस्य कुर्यात् समीक्षाम्। SIR इत्येतस्य समारम्भस्य अनन्तरम् आयोगदलस्य द्वितीयप्रवासः अस्ति एषः। विदेशमन्त्री डॉ एस जयशङ्करः रशिया राजधान्यां मॉस्को इत्यत्र स्वसमकक्षीयं सर्गेई लाव्रोव इत्येतम् अमिलत्। ऊर्जा निवेश व्यापारान् समेत्य द्विपक्षीय प्रकरणेषु अभवत् तत्र चर्चा। शेख हसीना इत्येतस्यै मृत्युदण्डश्रावणस्य अनन्तरं तद्विरोधे आवामी लीग इत्येतत् दलम् अद्य बांग्लादेशे देशव्यापिनं पिधानपरं प्रदर्शनं कुर्यात्। दलमेतत् दण्डश्रावणम् अवैधं ख्यापयत्। जापान देशे प्रवर्तमानायां डेफलिम्पिक्स प्रतियोगितायाम् अनुया प्रसादेन 10 मीटर मिते एयर पिस्टल स्पर्धावर्गे विश्वकीर्तिमानं संरच्य जितं स्वर्णपदकम्। प्राञ्जलि धूमलः अथ अभिनवदेशवालः रजतपदकं समार्जयताम्। प्रधानमन्त्री नरेन्द्र मोदी दिल्ल्यां षष्ठे रामनाथ गोयङ्का व्याख्यानकार्यक्रमे सम्मिलितः अभवत्। प्रधानमन्त्री रामनाथ गोयङ्का वर्यं भारतस्य विकासार्थं राष्ट्रोत्कर्षार्थं च समर्पितव्यक्तित्वेन संसूचितवान्। तत्र असौ कथितवान् रामनाथ गोयङ्का वर्यः लोकतान्त्रिकमूल्यानां स्थापनार्थं पत्रकारिताक्षेत्रं नूतनशिखरं यावत् प्रापितवान्। प्रधानमन्त्री 21 शताब्दस्य भारतम् अथ वैश्विकसमाह्वानानि आलक्ष्य उक्तवान् यत् साकाङ्क्षं भारतं विकासस्य समीचीनां दिशं प्रति अग्रेसरमस्ति। एतेन एव कारणेन सत्सु अपि कोविड प्रभृतिषु भीषणासु आपत्सु अपि विश्वे भारतस्य संवर्धनमितिः प्रतिशतं 7 अस्ति। वस्तुतः भारतं समग्र विश्वार्थं विकासप्रारूपत्वेन विद्यते। साल 2022 में यूरोपियन क्राइसिस के कारण पूरे दुनिया की सप्लाई चेन और एनर्जी मार्केट प्रभावित हुआ। इसका असर पूरी दुनिया पर पड़ा। इसके बावजूद भी 2022-23 में हमारी इकोनॉमी की ग्रोथ तेजी से होती रही। साल 2023 में वेस्ट एशिया में स्थितियां बिगड़ी, तब भी हमारी ग्रोथ रेट तेज रही। और इस साल भी जब दुनिया में अस्थिरता है, तब भी हमारी ग्रोथ रेट 7% के आसपास है। साथियों, आज जब दुनिया डिसरप्शन से डर रही है, भारत वाइब्रेंट फ्यूचर के डायरेक्शन में आगे बढ़ रहा है। प्रधानमंत्री तत्रैव उक्तवान् विकसितभारतस्य लक्ष्यपूर्तये पराधीनतापरा मानसिकता सर्वथा अस्माभिः त्यक्तव्या। मैकॉले द्वारा भारतीय शिक्षा व्यवस्थायाः छद्म परिवर्तनम् असौ तत्र उल्लिखितवान्। असौ विज्ञापितवान् कथं भारतीय ज्ञानपरम्परायाः दूषणं जातम्। परमधुना समयः आसन्नः यदा पराधीनविचारैः अपि सर्वे निवृत्ताः स्युः इति। हमने नई नेशनल एजुकेशन पॉलिसी में स्थानीय भाषाओं में पढ़ाई पर विशेष बल दिया है। और मैं बहुत स्पष्टता से कहूंगा, हमारा विरोध अंग्रेजी भाषा से नहीं है। हम भारतीय भाषाओं के समर्थन में हैं। साथियों, मैकाले द्वारा किए गए उस अपराध को 1835 में जो अपराध किया गया, 2035 10 साल के बाद 200 साल हो जाएंगे।
और इसलिए आज आपके माध्यम से पूरे देश से एक आह्वान करना चाहता हूं। अगले 10 साल में हमें संकल्प लेकर चलना है कि मैकाले ने भारत को जिस गुलामी की मानसिकता से भर दिया है, उस सोच से मुक्ति पाकर के रहेंगे। 10 साल हमारे पास बड़े महत्वपूर्ण हैं। बिहार विधानसभा निर्वाचने राष्ट्रीय जनतांत्रिक संयुत्याः प्रचंड विजयावाप्तये केंद्रीय मंत्री अर्जुन राम मेघवालः बिहारवासिभ्यः धन्यवादं विज्ञापितवान्। केंद्रीय मंत्री उक्तवान् एतावतः महतः जनादेशस्य अनन्तरं बिहार राज्ये विकासकार्यगतिः कथमपि अवरुद्धा न भविष्यति इति। बिहार राज्ये नवस्य प्रशासनस्य संघटनं समाश्रित्य भाजपा विधायकदलीयम् उपवेशनम् अद्य भवेत्। तावत् नूतनस्य नेतुः अपि चयनमद्यैव भवेत्। श्वः च राष्ट्रीय जनतांत्रिक संयुतेः विधायकदलीये उपवेशने मुख्यमन्त्रिणः नाम्नः अनुमोदनं भविष्यति। निर्वाचन आयोगस्य प्रतिनिधिमण्डलम् अद्य पश्चिमबंगालराज्यस्य यात्रायां भवेत्, यत्र हि एतत् प्रतिनिधिमण्डलं मतदातृसूच्याः गहन पुनरीक्षण प्रक्रियायाः समीक्षां कुर्यात्। वरिष्ठस्य उपनिर्वाचनायुक्तस्य ज्ञानेश भारती इत्येतस्य नेतृत्वे निर्वाचनायोगस्य दलमिदं वैद्युतिकीयस्य मतदानपरस्य यन्त्रस्य प्रथमस्तरीय निरीक्षणस्य कार्यशालायां सम्मिलितं भवेत्। अवधातव्यमस्ति यत् SIR इत्येतस्याः प्रक्रियायाः अनन्तरम् आयोगस्य इदं द्वितीयचरणात्मकं निरीक्षणकार्यम् अस्ति। भारतीयः विदेशमन्त्री S जयशंकरः शंघाई सहयोग संघटनस्य शासनाध्यक्षपरिषदः द्विदिवसीये उपवेशने सहभागितां कृतवान्। एतस्मिन् अवधौ असौ रशियादेशस्य विदेशमन्त्रिणा सर्गेई लाव्रोव इत्येतेन सह द्विपक्षीयवार्ताक्रमे सम्मिलितः अभवत्। सहैव 23तमस्य भारत-रशिया वार्षिक शिखर सम्मेलनस्य सज्जताः अपि असौ समीक्षितवान्। एतत् सर्वं च संसूचनम् असौ X इत्येतस्मिन् जनसञ्चारपटले अकरोत्। असौ तत्र विज्ञापितवान् यत् स्वसमकक्षीयेण सर्गेई लाव्रोव इत्येतेन सम्मिल्य प्रसन्नः अस्मि। अत्र ऊर्जानिवेश व्यापारादिकं समेत्य विविधप्रकरणेषु चर्चा अभवत्। परस्परं च विचारविनिमयः जातः। have been greatly helpful in advancing our bilateral cooperation and also sharing perspectives on important regional, global and multilateral issues. This particular occasion for me is all the more important as we prepare for President Putin's visit to India for the 23rd annual summit. A number of bilateral agreements, initiatives and projects are under discussion in various fields. We look forward to the finalization in the coming days. This will certainly add more substance and texture to our special and privileged strategic partnership. विगत वर्षे बांग्लादेश प्रशासनं विरुद्ध्य कृते व्यापक विरोध प्रदर्शनावधौ मानवतायाः विरुद्धम् अपराधेभ्यः सोमवासरे अन्ताराष्ट्रिय आपराधिक न्यायाधिकरणेन बांग्लादेशस्य अपदस्थायै प्रधानमन्त्रिपदासीनायै शेख हसीना इत्येतस्यै तस्याः अनुपस्थित्यां मृत्युदण्डः श्रावितः। तावत् न्यायाधिकरणेन स्पष्टीकृतं यत् विगतवर्षस्य जुलाई मासस्य 15 दिनाङ्कतः गतमासस्य 15 दिनाङ्कं यावत् छात्रनेतृत्वयुतेषु विरोधप्रदर्शनेषु घातककार्याचरणस्य पृष्ठे हसीना इत्येतस्याः एव संयोजनम् आसीत् इति। बांग्लादेशस्य पूर्व प्रधानमन्त्रिपदासीनायै अथ आवामी लीग इत्येतस्य दलस्य अध्यक्षायै शेख हसीना इत्येतस्यै मृत्युदण्डश्रावणस्य अनन्तरं तद्विरोधे आवामी लीग इत्येतत् दलम् अद्य बांग्लादेशे देशव्यापिनं पिधानपरं प्रदर्शनं कुर्यात्। आवामी लीग इत्येतेन दलेन कथितं यत् अन्ताराष्ट्रिय आपराधिक न्यायाधिकरणस्य एतत् दण्डश्रावणम् अवैधम् अस्ति। तावत् स्थितिं समीक्ष्य तत्र प्रशासनेन सर्वेषु संवेदनशीलक्षेत्रेषु सुरक्षाव्यवस्थाः संवर्धिताः सन्ति। बांग्लादेशे पूर्वं
प्रधानमन्त्रिपदासीनायै शेख हसीना इत्येतस्यै अन्ताराष्ट्रियापराधन्यायाधिकरणेन मृत्युदण्डः श्रावितः। तावत् स्वमृत्युदण्डस्य प्राप्तायाः सूचनायाः अनन्तरं शेख हसीना इत्येषा कथितवती यत् अहं मानवाधिकाराणां हननपरान् आरोपान् निरस्तीकरोमि। अयं च निर्णयः पूर्वाग्रहेण अथ पूर्णतया राजनीत्या प्रेरितः अस्ति। अनुक्रमं तावत् शेख हसीना इत्येषा उक्तवती यत् ICT इत्युक्ते अन्ताराष्ट्रियापराधन्यायाधिकरणस्य पार्श्वे एतस्य निर्णयस्य लोकतान्त्रिकः अधिकारः नास्ति। अनया इतोपि कथितं यत् इदं न्यायाधिकरणं तादृशम् अल्पावधिकं प्रशासनं चालयति यस्य पार्श्वे कोऽपि लोकतान्त्रिकजनादेशः नास्ति। एतेन सहैव अस्य अधिकरणस्य निर्णयः स्पष्टरूपेण राजनीतिकप्रेरणया सञ्चालितः अस्ति इति। चाणक्यरक्षा संवाद इत्याख्यस्य द्विदिवसीयस्य कार्यक्रमस्य शुभारम्भः एतस्य मासस्य 27 दिनाङ्कात् भविष्यति। तावत् शक्तं सुरक्षितम् अथ विकसितं भारतम् इत्येतस्मिन् विषये आयोक्ष्यमाणस्य संवादस्य लघुदृश्याङ्कनं थलसेनाप्रमुखः जनरल् पदासीनः उपेन्द्र द्विवेदी ह्यः उद्घाटितवान्। एतस्मिन् अवसरे उपेन्द्र द्विवेदीवर्यः सेनायाः एकीकरणविषयतः चीन पाकिस्तान देशयोः नीतिं यावत् मुक्तकण्ठेन स्ववक्तव्यं प्रकाशितवान्। अनतिचिरं दिल्ल्यां जातं विस्फोटाक्रमणम् आलक्ष्य असौ अकथयत् यत् राजनीतिगता इच्छाशक्तिः एव अस्माकं प्रतिरोधकक्षमता अस्ति इति। अब सिंदूर में सबसे हमने बात क्या सीखी कि हमें निर्णय लेने के लिए वक्त नहीं मिलेगा। दूसरी चीज, हमें हर स्तर पे अलग अलग जगह पे निर्णय लेने पड़ेंगे। तो इसके लिए थिएटराइजेशन मेरे ख्याल से बहुत अहम भूमिका निभाएगा। अभी 88 घंटे में अगर आपको पूरी लड़ाई लड़नी है तो आपने पूरी जितनी भारत देश की ताकत है पूरी झोंकनी है आपने। अगर आप बोले नहीं जी सिर्फ अभी सिर्फ एयरफोर्स करेगी फिर देखेंगे हम, उसके बाद श्री गणेश होगा, अभी सिर्फ नेवी करेगी फिर देखा जाएगा, ऐसे नहीं होगा। अगर हमने किसी देश को हराना है और उसको सिखाना है कि भारत देश की कितनी ताकत है तो हमें सारी ताकत एक साथ झोंकनी पड़ेगी। जपान देशस्य टोक्यो नगरे प्रवर्तमानायां डेफलिम्पिक्स प्रतियोगितायाम् अनुया प्रसादेन 10 मीटर मिते एयर पिस्टल स्पर्धावर्गे विश्वकीर्तिमानं संरचितम्। अथ सहैव स्वर्णपदकमपि जितम्। प्राञ्जलि धूमलः अथ अभिनव देशवालः तावत् रजतपदकं समार्जयताम्। तावत् भारतेन एतस्यां प्रतियोगितायाम् एतावता 7 पदकानि सन्ति विजितानि। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।